नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मयोगमिति तृतीय अध्यायात् समुद्धृतः 28तमः श्लोकः अहमत्र पठामि। तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते। अतः श्लोकस्य पदच्छेदः तत्त्वविद् तु महाबाहो गुणकर्मविभागयोः गुणाः गुणेषु वर्तन्ते इति मत्वा न सज्जते। अथ श्लोकस्य अन्वयः। हे महाबाहो, गुणकर्मविभागयोः तत्त्वविद् तु गुणाः गुणेषु वर्तन्ते इति मत्वा न सज्जते। अनन्तरं श्लोकस्य सारांशश्च। हे महापराक्रमिन् अर्जुन, गुणानां कर्मविभागानां च तत्त्वज्ञानी नरः इन्द्रियाणि सत्वरजस्तमो गुणेषु व्यापरन्ति इति ज्ञात्वा कर्मासक्तः न भवति इति श्लोकस्य सारांशः। धन्यवादः।